पुरुषसूक्त संस्कृत हरि ओं सहस्रशीर्ष पुरुखः सहस्राक्षः सहस्रपात स विश्वतोरुत्वा तिष्ठदशाङ्गुलं पुरुख एवेदं सर्वयद्भूतं उत मृत शानो यदनेनातिरोहति एतवानस्य महिमातु जायाश्च पुरुखः पादस्य विश्वभूतानि त्रिपदस्यामृतं दिवि त्रिपदो द्वम् उदत्पुरुखं पादसेहा भवत्पुना ततो विश्वं व्यप्रमात शनशनेयी जायत विराजो अधिपुरुखः सजातो अत्यरिचत पश्चाद् भूमिमथो पुरः यत्पुरुखे न ह पिशा देवा यज्ञ वसतो अस्य सीदाज्यं ग्रीष्म इद्मः शरददाविः तं यज्ञणपुरुख जातमग्रतः तेन देवा अयजन्त ऋषयश्च ये तस्मज्ञात सर्वभूतः समृत पृषदाज्यं पशन्ता चक्रे वायव्या नरण्यानं रामश्च ये तस्मद्दात् सर्वभूतः रुचः सामानि जन्धिरे छन्दसि जन्धिरे तस्मद् जस्तस्माद्जायत तस्मद्श्वा अजायत एके चोभया दत्तः गावः जन्धिरे तस्मात् तस्मजाता अजावयः यत्पुरुखं व्यदधुः कतिधा व्यकल्पयन् मुखं किमस्य को बाहुका पादा उच्यते ब्राह्मणोऽस्य मुखमासीद बाहुराजन्यः कृतः पूरुतदस्य यद्वश्यः पद्भ्यां शूद्रो अजायत चन्द्रमा मनसो शहो सूर्यो अजायत मुखदिन्द्रश्छनिश्च जायत। नाभ्या आसीदन्तरिक्षं कृष्णौः समवर्तत पदभ्यां भूमिर्दिशः श्रोत तथा लोक अकल्पयन् सप्तस्यासन परिधय श्रीः सप्तः समिधः कृताः देवाय दद्य तन्मना अबन्धन् ऊरुखं पशुम यज्ञेन देव देवास्तानि धर्माणि प्रथमनासन् देहनाकं महिमानः सचन्त यत्र पूर्वे साध्यः सन्ति देवः इति पूरुष सूक्तं सम्पूर्णम्